श्लोकः प्रायः इदानीं सप्तदश श्लोकः अथवा अष्टादश सप्तदश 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 मिनिट हरे नमः अहं भवान् भवश्चैव यैमे मुनयो अग्रजाः सुरासुर नरा नागाः खगाः मृगा सरीसृपाः गन्धर्व अप्सरसो यक्षाः रक्षो भूतगणोरगाः पशवः पितरः सिद्धाः विद्याद्राः चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभूकसः ग्रहर्क्षकेतवस्तारात्तडितः स्तनयित्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्चेत् एतद् विशेषरूपेण एतदुक्तं गतकक्षायाम् इदानीं रेकार्ड् न अभूत् वा अभूत् वर्तते इदानीं चलन् इदानीं न ह्यः गतकक्षायाः गतकक्ष्यायाः न कृतम् आम् मम विस्मृत्य जाता हरे नमः अन्ये च विविधा जीवा जलस्थलनवोकसः ग्रहर्क्ष केतवस्तारातडितस्तनयित्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्चेत् तेनेदमावृतं विश्वं वितस्तम् अधितिष्ठत इति अत्र एतदस्माभिः उक्तं सर्वं पुरुष एव इदं भूतं भव्यं भवच्चेत् इति उक्तम् अर्थात् अग्रजाः मुनयः सनकादयः एतत् सर्वम् उक्तम् एतत् सर्वं पुनः सर्वं पुरुष एव इदम् इति उक्तम् चराचरात्मकं समस्तं जगत् भगवतः सकाशात् उत्पन्नं वर्तते जगत् आचार्य एतत् जगत् क्षम्यताम् न दृश्यते चित्रं भावचित्रं न हरि ओम् ओ एवम् अतः एतत् सर्वं पुरुष एवेदम् इति अत्र लिखितं वर्तते पुरुषसूक्तेऽपि एतदेव उक्तं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहाति इति सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् इति पुरुषसूक्ते सृष्टिप्रकारम् उक्त्वा अनन्तरं पुरुष एवैदं सर्वं यद्भूतं यच्च भव्यम् इत्यादिकं तत्र उक्तं वर्तते तत्रापि अयमेव अर्थः पुरुष एव इदं सर्वम् इत्यस्य चराचरात्मकं जगत् यद्वर्तते तस्य पुनः नारायणस्य च अभेदः इति नार्थः तस्मादेव समुत्पन्नाः एतत् सर्वं तस्मादेव जगत् समुत्पन्नम् इत्युक्त्वा यत्र कार्यकारणभावो वर्तते तत्र अभेदः कथं वा वक्तुं शक्यते अतः तत्र पुरुषे एव इदं सर्वम् इत्यस्य अर्थः कः इति अत्रापि विचार्यते यददीना यस्य सत्ता
तत्तदित्येव भण्यते इति वचनात् पुरुष एव इदं सर्वम् इत्यस्य अर्थः कः? भगवदधीनत्वं जगतः वर्तते इति दृष्ट्या पुरुष एव इदं सर्वम् इति प्रयोगः विहितः। अपि च इति एकमुत्तरम्। अथवा पुरुष एव इदं सर्वं यद्भूतं यच्च भव्यम् इति पुरुषेणैव इदं सर्वं व्याप्तम् आतृणात् आकरीषात् सर्वं भगवान् इति मिथ्या दृष्टिः एषा। सर्वं भगवान् इति मिथ्या दृष्टिः एषा। अतः तत्र पुरुष एव इदं सर्वम् इत्यस्य एवमर्थः। तत्र पुरुषेण एव इदं सर्वं व्याप्तम् इत्यर्थः। एवञ्च अर्थद्वयं स्वीकृत्य पुरुष एव इदं सर्वम् इति इदं वाक्यं व्याख्यातव्यम्। तदेव उत्तरत्र अस्मिन्नेव श्लोके तदपि उच्यते। तेनेदम् आवृतं विश्वं वितस्तिम् अधितिष्ठत इति उक्तम्। वितस्तिमात्रम् अर्थात् जीवहृदयम् अधितिष्ठता तेन पुरुषेण सर्वं पुरुष एव इति मन्यते भेदवत् जगत्। वितस्तिमात्रं हृदयम् आस्थाय व्याप्नुते जगत् इत्यादेः इत्यादि प्रमाणम् उपलभ्यते। अतः सर्वं सिद्धं सर्व एव सर्वः सर्वं पुरुष एव इति मन्यते। यद्यपि भगवतः ईश्वरस्य च भेद एव वर्तते, जगतश्च भेद एव वर्तते, तथापि पुरुष एव इदं सर्वम् इति यदुक्तं तदधीनत्वात् तत् पुरुष एव इदम् इति अभेदरूपेण उच्यते। तथा कथनं शक्यते, तथा कथनं भवितुमर्हति। यतः यदधीना यस्य सत्ता तत्तदित्येव भण्यते इति न्यायः वर्तते। अतः भगवदधीनत्वं जगतः वर्तते इति दृष्ट्या पुरुष एव इदं सर्वम् इति उच्यते। अथवा पुरुषेण वितस्तिमात्रम् अर्थात् जीवहृदयम् अधितिष्ठता तेन पुरुषेण सर्वं पुरुष एव इति भण्यते भेदवत् जगत्। वितस्तिमात्रम् अर्थात् हृदयम् आस्थाय सर्वमपि जगत् व्याप्नोति सः भगवान्। अतः इदं पुरुष एव इदं भूतं सर्वं भूतं भव्यं भवच्चेत् इति उक्तम्। तदेव उच्यते तेनेदमावृतं विश्वं वितस्तिम् अधितिष्ठत इति अस्तदेव स्पष्टमुक्तं। स्वधिष्ठ्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसो एवं विराजं प्रतपन् एवं विराजन् प्रतपन् तपत्यन्तर्बहिः पुमान्। तदेव उच्यते हृदय उपाधि अवच्छिन्नस्य हरेः हृदये एव जीवोऽपि वर्तते, भगवानपि वर्तते। एवञ्च हृदयरूप उपाध्यवच्छिन्नत्वं यथा ईश्वरस्य उच्यते तथा जीवस्यापि वर्तते किल। एवञ्च जीव एव ब्रह्म, जीवः एव ब्रह्म इति वक्तुं शक्यते। यतः उभयोरपि हृदये एव अवस्थानम्। एवञ्च जीवब्रह्मणोः ऐक्यं स्वीकर्तुं शक्यते। अतः जीव एव सर्वत्र व्याप्तः इति कुतो न वक्तव्यम् इति चेत् अतः अत्र उच्यते जीवात् अयं भगवान् विलक्षणः इति जीववैलक्षण्यम् अत्र उक्तं। स्वधिष्ण्यं प्रतपन् प्राणः बहिश्च प्रतपत्यसौ इति तपसन्ताप दर्शनयोः इति धातुः। अतः स्वधिष्ण्यं नाम स्वस्थानम् इत्यर्थः। स्वधिष्ण्यम् अर्थात् स्वस्थानं हृदयम् अधिष्ठाय अन्तः सर्वं प्रतपन् अर्थात् अन्तः यद्यद् विद्यते तत् सर्वं प्रतपन् इत्यस्य पश्यन्नसौ प्रकृष्टचेष्टायोगात्
सः प्राणः इति तस्य नामधेयं। प्राणनाम इति वर्तते। प्रतपन् प्राणः। प्राणः इति कुतः तस्य नामधेयम् इति चेत् प्रकर्षेण अनति चेष्टते इति प्राणः। अतः प्रकृष्टचेष्टायोगात् प्राण इति भगवतः परमात्मनः नाम भवति। एवञ्च प्राणः बहिश्च प्रजपत्यसौ। अयं भगवान् अन्तःस्थितः सन् सर्वन् पश्यन्नेव असौ परमात्मा देहात् बहिश्च बहिष्टान् विषयान् अपि प्रतपति। प्रतपति इत्यस्य तापं करोति इति नार्थः। अत्र प्रतपति इत्यस्य पश्यति इत्यर्थः। यतः प्रतपति इत्यस्य तापं करोति इति अर्थो किल, तपसन्तापे इति धातुः इति चेत् तथा न। यतः अन्यः धातुः वर्तते तपसन्तापदर्शनयोः इति धातुः। अतः तपसन्तापदर्शनयोः इति धातुः। अतः प्रतपति इत्यस्य प्रकृष्टतया पश्यति इति दर्शनार्थकः अत्र धातुः। अतः प्रतपन् इत्यस्य प्रतपति इत्यस्य पश्यति इत्यर्थः। एवं विराजं प्रतपन् तपत्यन्तर्बहिः पुमान् इति तदेव उक्तम्। अनन्तरम् एवं विराजं प्रतपन् इति वर्तते। एवं विराजं प्रतपन् इत्यस्य अर्थः एवं विराट् इति अण्डस्य नामधेयं। विराडाख्य अण्डं तदन्तस्थितान् सर्वपदार्थान् प्रतपन् इत्यस्य पुनः पश्यन् सः बहिः ब्रह्माण्डात् बहिष्टान् विशेषादिमूलप्रकृत्यन्तान् सर्वान् अपि पदार्थान् अपि अशेषविशेषाकारेण तपति पुनः पश्यति। अर्थात् ब्रह्माण्डस्थितान् सर्वान् विषयपदार्थान् सर्वान् अपि देवान् सह पश्यति। ब्रह्माण्ड बहिस्थितान् अपि सर्वान् अपि अशेषविषयान् अशेषविशेषाकारेण च सः तपति इत्यस्य पश्यति इत्यर्थः। एवञ्च पश्यन् स्वदिष्ण्यं देहं स बहिष्टान् विषयान् अपि एवमण्डान्तरं पश्यन् बहिः सर्वं च पश्यति इति सुस्पष्टम् अन्यत्र उक्तं वर्तते। अतः अत्र प्रतपन् इत्यस्य पश्यन् इत्यर्थः। स्वदिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपन् तपत्यन्तर्बहिः पुमान् इति उक्तम्। एवञ्च सः सर्वत्र व्याप्तः वर्तते, अतएव पुरुष एव इदं सर्वम् इत्युच्यते। सर्वेषां हृदयगुहेषु भगवान् वर्तते, न केवलं देहे परन्तु हृदये स्थित्वा बह्यस्तान् सर्वान् विषयपदार्थान् अपि सः पश्यति। तथैव ब्रह्माण्डस्य अन्तः, न केवलं ब्रह्माण्डस्य अन्तः, ब्रह्माण्डात् बहिः यद्यद्वर्तते तत्सर्वमपि अशेषविशेषाकारेण पश्यति। लक्ष्मीः अपि पश्यत्येव, परन्तु भगवान् कृष्णः विष्णुः अशेषविशेषाकारेण सर्वं सः पश्यति। अनन्तरम् उच्यते सोऽमृतस्य अभयस्य ईशः। सः अमृतस्य अभयस्य ईशः। मर्त्यम् अन्नं यदत्यगात् महिमा एष ततो ब्रह्मन् पुरुषस्य दुरत्ययः इति उक्तम्। अनन्तरम् एतदुच्यते अमृतस्य अभयस्य सः ईशः। संसारभयः संसारात् भयं येषां न विद्यते ते पुनः अमृताः अर्थात् मुक्ताः इत्यर्थः। एवञ्च संसारभयरहितानां
मुक्तानाम् अपि अयमेव ईशः तदेव उच्यते अभयस्य अमृतस्य सः ईशः इति। अतः संसार भयरहितानां मुक्तानाम् अपि अयं भगवान् एव ईशः। पूर्वं किमुक्तं सर्वं सः पश्यति इत्यस्य पश्यति इति एकः अर्थः, पश्यति इत्यस्य जानाति इत्यपि अर्थः वर्तते। सर्वम् अंडा ब्रह्माण्डस्थितान् पदार्थान् सः जानाति, ब्रह्माण्डात् बहिः स्थितान् पदार्थानपि अचेत विशेषाकारेण सः जानाति। अतः सः सर्वज्ञः भवति, सर्वं जानाति सः। एवं चेत् मुक्तानां विषये किम् इति प्रश्नः समुत्पन्नः। अतः उच्यते अत्र सः अमृतस्य अभयस्य ईशः। अतः भय संसार भयरहितानां मुक्तानाम् अपि स एव ईशः। अतएव विष्णुसहस्रनाम स्तोत्रे किम् उक्तं मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च इत्यत्र मुक्तानां परमागतिः इति उक्तं। मुक्तानां पुरुषाणामपि अयमेव गतिः, अयमेव रक्षकः, अयमेव स्वामी इत्यर्थः। प्रकृति महदादितत्त्वानां तथैव तत्र ताभिः बन्धनं प्राप्नुवन्ति ये संसारी जीवाः तेषामपि अयमेव स्वामी। एवञ्च संसारस्थितानां जीवानाम् अपि स्वामी भवति, मुक्तानामपि अयमेव स्वामी, अयमेव गतिः। मुक्तौ अपि सर्वे ये मुक्ताः सन्ति जीवाः, ब्रह्मादयः जीवाः सन्ति, ते सर्वे भगवदधीनाः भवन्त्येव। अतः यदि भगवदधीनाः न भवन्ति तर्हि तेषां मुक्तिमेव न प्रयच्छति सः। अतः तेनैव मुक्ताः सर्वे जीवाः, तत्रापि मुक्तौ अपि भगवदधीनाः भवन्त्येव। तत्र गत्वा भगवतोऽपि वयमेव उत्तमाः इति सर्वस्वतन्त्राः इति कदापि न भावयन्ति ते मुक्ताः। एतावदेव भगवतः महिमा इति न, इतोपि वर्तते। अयं महिमा, अस्य महिमा अपारः इत्युच्यते अत्र। तदेव उच्यते सोऽमृतस्य अभयस्य ईशः मर्त्यम् अन्नं यदत्यगात् इति वर्तते। अस्य अर्थः कः इति चेत् अमुक्तप्रपञ्चात् वैलक्षण्यं, मुक्तप्रपञ्चवैलक्षण्यमपि तस्य वर्तते। सः पुरुषः, अत्र अन्वयः एवं, सः पुरुषः अभयस्य जननादिभयरहितस्य अमृतस्य अनन्तमुक्तसमुदायस्य ईशः स्वामी इति। कुतः कथं स्वामित्वम् अस्य इति चेत् सर्व अभीष्टदानेन तैः यद्यद् इच्छति, तैः यद्यद् तत्र अभिलषन्ति ते तेषां सर्वमपि ददाति भगवान् एव। अतः सर्वाभीष्टं ददाति, अतः स्वामी भवति। अपि च एतदुक्तं मर्त्यम् अन्नं यदत्यगात् इति वर्तते। आत्मनोन्नं आत्मनः अन्नं भोग्यं नित्यमुक्तलक्ष्मीतत्त्वं तदभिमन्यमानम् अव्यक्तं जडं तत्कार्यं मर्त्यं देहनाशादिना विनाशिनं महदादितत्त्वाभिमानिनं ब्रह्मादि सर्वजीवसमुदायं तानि तत्त्वानि च अत्यगात्। अनाद्यनन्तकालतः सः अत्यगात् अतिक्रम्य वर्तते इत्यर्थः। अर्थात् इदानीं मर्त्यम् अन्नं यदत्यगात् इत्यस्य मर्त्यम् इत्यस्य अर्थः कः? आत्मनः अन्नम्, अन्नम् इति वर्तते। अन्नं नाम भोग्यं, नित्यमुक्तलक्ष्मीतत्त्वं तदन्नम् इत्युच्यते। तदभिमन्यमानम् अव्यक्तं जडं
तत्कार्यं मर्त्यम् अर्थात देहनाशादिना विनाशयुक्तं महदादि तत्वाभिमानिनं ब्रह्मादि सर्वजीव समुदायम् ब्रह्मापि ब्रह्मणः अपि विनाशो वर्तते सर्वजीव समुदायानाम् अपि समुदायस्य च विनाशो वर्तते अतः एतत् सर्वं मर्त्यम् इत्युच्यते अन्नम् इत्यनेन आत्मनो अन्नम् अन्नं नाम भोग्यम् अन्नं न इत्यनेन किमुच्यते नित्यमुक्तलक्ष्मीतत्त्वम् अन्नम् इति शब्देन अत्र उच्यते तदभिमन्यमानम् अव्यक्तम् अर्थात् या जडप्रकृतिर्वर्तते तस्याः जडप्रकृतेः अभिमानिनी वर्तते लक्ष्मीः अतः अव्यक्ततत्त्वेन लक्ष्मीतत्त्वेन अभिमन्यमानं किं प्रकृतितत्त्वं तदपि अन्नम् इत्युच्यते तज्जडं जडं तत्कार्यं किं तत्सर्वं मर्त्यं देहनाशादिना विनाशयुक्तं महदादितत्त्वम् अपि च तदभिमानिनं ब्रह्मादि सर्वजीवसमुदायं तानि तत्त्वानि च सः अत्यगात् सः अतिक्रान्तवान् तस्मादपि अत्यन्तम् उत्तमः इति अत्र उच्यते अतः महिमा एष ततो ब्रह्मन् पुरुषस्य दुरत्ययः इति उच्यते ब्रह्मादितत्त्वं पक्षान्तर्भूतम् इति यत् ततः महिमा एष ततः तस्मादेव अर्थात् ब्रह्मादिजीवराशिमपि सः एव रक्षति स एव पालयति अन्ते विनाशमपि तेषां स एव ददाति अतः ततः तस्मात् कारणात् इत्यर्थः तस्मात् अव्यक्तम् आत्मनोऽन्नं च महदादिविनाशि च यदतीतः परो विष्णुः स एवातो विमोक्षत् इति स्मृतिः वर्तते पुराणवाक्यम् एवं वर्तते अव्यक्तम् आत्मनो अन्नं च आत्मनः अन्नं किम् अव्यक्तम् महदादि किं भवति विनाशि च यदतीतः परो विष्णुः एतत् सर्वास्मादपि अतीतो वर्तते कः परः विष्णुः स एव अतः विमोक्षत् अतः स एव मोक्षम् अस्माकं सर्वेषां ददाति स्वामी भवति इति वर्तते एवञ्च महिमा एषो ततो ब्रह्मन् पुरुषस्य दुरत्ययः अतः उक्तं तस्य महिमा एवं वर्तते इतोपि वर्तते तद् अपारः दुरत्ययः अपारः पादोस्य सर्वभूतानि पुंसस्थितिविदो विदुः अमृतं क्षेममवयं त्रिमूर्ध्नो आधायि मूर्धसु इति पुनः पुरुषसूक्तस्यैव अत्र व्याख्यानं दृश्यते तत्र पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि इति पुरुषसूक्ते वर्तते तदेव अत्र उच्यते इदानीं पादोऽस्य सर्वभूतानि पुंसस्थितिविदो विदुः इति उच्यते अस्य अर्थः कः जीवानां परमात्मनः अंशत्वं वर्तते एवञ्च कथं दुरत्ययत्वं महिम्नः इति तस्य महिम्नः दुरत्ययत्वं कथम् इति चेत् इदानीम् उक्तं पादोस्य सर्वभूतानि स्वरूपांशः भिन्नांशः इति भगवतः अंशद्वयं वर्तते अयं प्रमेयविचारः इदानीम् उच्यते अत्र अतः अत्र अंडर्लैन् करणीयं भवति भवद्भिः अहमपि पेन् स्वीकृत्य अंडर्लैन् करोमि
एतत् सर्वं पुरुषसूक्तस्य व्याख्यानं भवति। तदेव पादोस्य विश्वाभूतानि इति उक्तम्। अतः भगवतः अंशद्वयं वर्तते, स्वरूपांशः भिन्नांशः इति इति हरेः अंशद्वयं वर्तते। तत्र सर्वभूतानि इत्यस्य अर्थः कः? सर्वजीवाः इत्यर्थः। अस्य पुरुषस्य पादः, पादः इत्यस्य भिन्नांशः इति स्थितिविदः सर्वस्य यथावत् स्थितिज्ञाः विदुः। स्थितिविदः पुंसः स्थितिविदः विदुः इति वर्तते। अर्थात् भगवता सर्वभूतानि इत्यस्य सर्वे जीवाः अनन्तानन्तजीवाः भगवतः पादः अस्य पादः। अर्थात् सर्वे जीवाः भगवतः सकाशात् भिन्नांशाः, भिन्नांशाः अर्थात् जीवानां भगवतश्च भेदो वर्तते। पादोऽस्य विश्वाभूतानि इति उक्तम्। अस्य अर्थः सर्वे जीवाः भगवतः सकाशात् भिन्नांशाः भवन्ति। भगवतः स्वरूपांशाः के इति चेत् मत्स्यकूर्मवराहादयः दशावताराः, भागवते उक्त अन्य अवताराः भगवदवताराश्च भगवतः स्वरूपांशाः इत्युच्यन्ते। एवञ्च हरेः अंशद्वयं वर्तते, भिन्नांशः स्वरूपांशः इति। मत्स्यकूर्मवराहादयः स्वरूपांशाः इत्युच्यन्ते, सर्वे जीवाः भिन्नांशाः इत्युच्यन्ते। कुत्र उक्तम् इति चेत् अत्रैव उच्यते। पादोस्य सर्वभूतानि इत्यत्र अस्य पुरुषस्य पादः भिन्नांशः इति स्थितिविदः विदुः इति। स्थितिविदः सर्वस्य यथावत् स्थितिं विन्दन्ति इति स्थितिविदः, स्थितिज्ञाः विदुः इत्यर्थः। अतः खद्योतस्य कालाज्ञंशत्वेपि तन्महिमा अत्ययत्वं यथा नास्ति प्रमाणविरुद्धत्वात् एवं जीवानाम् अपि इति भावः। इदानीं खद्योतः वर्तते, खद्योतस्य प्रलयकालगत यः अग्निर्वर्तते तादृशकालाज्ञंशत्वं वर्तते वा न वा? वर्तते, वर्तते। तन्महिमा इति तन्महिमात्ययत्वं यथा नास्ति, परन्तु खद्योतस्य भगवन्महिमात्ययत्वं यथा नास्ति प्रमाणविरुद्धत्वात् एवं जीवानामपि भगवतः यः महिमा वर्तते तदत्ययत्वं जीवानां नास्ति इति उच्यते। तर्हि स्वरूपांशाः के इति चेत् कुत्र सन्ति स्वरूपांशाः इति चेत् अत्रैव उक्तम्। अमृतं क्षेममभयं त्रिमूर्धो अधायि मूर्धसु इति उक्तम्। अमृतम् अनन्तासनाख्यम् अमृतम्। अमृतं नाम वैकुण्ठस्थानं त्रिविधं भवति। श्वेतद्वीपः, वैकुण्ठः, अनन्तासनः इति भवति। एवञ्च पुरत्रयं त्रिमूर्ध्नः इति अत्र उक्तं। त्रिमूर्ध्नः, मूर्धा धाम इत्यस्य अर्थः, तदेव उक्तम्। अमृतम् अनन्तासनाख्यम् एकम्, अनन्तरं क्षेमम् इति उक्तं, वैकुण्ठाख्यम्। अभयम्
इति उक्तं श्वेतद्वीपाख्यम् इति पुरत्रयं त्रिमूर्ध्नः अर्थात् हरेः त्रिषु मूर्धसु अधायि धृतं हरेः त्रिषु मूर्धसु अधायि धृतम् एतत् स्थानत्रयं हरेः त्रिषु मूर्धसु धृतं वर्तते अतः त्रिमूर्धा इति भगवतः नामधेयं त्रिमूर्ध्नः मूर्धसु अधायि इति अत्र लिखितम् एवञ्च अमृतं क्षेमम् अभयम् इति मुक्तिस्थानं त्रिविधं त्रिविध मोक्षस्थानं भगवतः शीर्षत्रये एतत् मोक्षस्थानं त्रिविधं मोक्षस्थानं भगवतैव धृतं वर्तते इत्युच्यते एवञ्च कथम् इति चेत् रूपान्तरेण सः एतत् सर्वं धृतवान् इत्यर्थः नन्वनेन प्रश्नपरिहारः कथम् आगतः इत्यस्यापि पुनः इदमेव उत्तरं तथा हि त्रिविधाः मुरः जीवाः तान् अत्र त्रिमूर्ध्नः इति वर्तते त्रिमूर्ध्नः इति शब्दस्य अर्थः कः एकः अर्थः उक्तः त्रिषु मूर्धसु ददाति सः अतः त्रिमूर्धा इत्युच्यते त्रिषु मूर्धन् शब्दः मूर्धा मूर्धानो मूर्धानः इति वर्तते मूर्धा इत्यस्य अर्थः कः शिरः इत्यर्थः त्रिषु मूर्धसु त्रिषु मस्तकेषु लोकत्रयं सः धृतवान् अतः भगवतः नामधेयं किं त्रिमूर्धा इति भगवतः नामधेयं त्रिमूर्ध्नः लोकत्रयधारकस्य विष्णोः इत्यर्थः मूर्धसु अमृतं क्षेमम् अभयम् अधायि इति अत्र अन्वयः उक्तः एकः अर्थः इदानीम् अपरः अर्थः उच्यते इदानीं सः अर्थः कः इति चेत् मूर्धशब्दस्य त्रिमूर्ध इति शब्दस्य एवमर्थः जीवाः त्रिविधाः वर्तन्ते मुक्तियोग्याः नित्यसंसारिणः तमोयोग्याः इति जीवे त्रैविध्यं वर्तते अतः त्रि इत्यस्य त्रिविधाः मुरः मूर्धा इत्यस्य इदानीं व्युत्पत्तिरुच्यते मुरः इत्यस्य अर्थः कः जीवाः इत्यर्थः मरणशाली देहवत्वात् मुरः जीवाः तान् धत्ते सर्वान् अपि जीवान् धारणं करोति भगवान् विष्णुः अतः त्रिमूर्धा इति तस्य नामधेयम् त्रिविधाः मुरः जीवाः तान् धत्ते इति त्रिमूर्धा तस्य हरेः अमृतम् अनन्तगतं रूपम् अनन्तासनम् अनन्तगतं रूपं किम् उच्यते अनन्तासनम् इति उच्यते अनन्तरं तत् अनन्तासनम् इति तस्य हरेः अनन्तगतं रूपम् अनन्तासनम् इत्युच्यते तत्रैव एवं श्वेतद्वीपगत्य मध्ये एकं भगवतः रूपं वर्तते वैकुण्ठेपि विकुण्ठायाः अपत्यं पुमान् वैकुण्ठः अतः वैकुण्ठाख्यं रूपं भगवतः तत्र वर्तते श्वेतद्वीपासनमध्येपि भगवतः रूपं वर्तते इति अस्माभिः ज्ञातव्यम् एतत् सूक्तम् एवञ्च अनन्ते इदानीम् उच्यते अमृतम् इति वर्तते
अमृतम् इत्यस्य अस्माभिः किम् उक्तं, कः अर्थः उक्तः इति चेत् अमृतं नाम अनन्तासनम्, अनन्तासनाख्यं मोक्षः इति अस्माभिः अर्थः उक्तः। अमृतम् इत्यस्य अनन्तासनाख्यम् इति अर्थः कथम् उपलब्धः इति चेत् अमि अमि अनन्तम् अमृतम् इति वर्तते। अमृतम् इत्यस्य अमि ऋतम् अमृतम्, अमि ऋतम् अमृतम्। अमि इत्यस्य अर्थः कः? मि इत्यस्य मितिः इत्यर्थः, अमि इत्यस्य मा इत्यस्य मितिः इत्यर्थः। मि इति सप्तमी विभक्तिः, अमि इत्यस्य अन्तः नास्ति, अनन्तः इत्यर्थः। अतः अमिः इत्यस्य अर्थः कः? अनन्ते, अनन्ते ऋतं, ऋतं नाम ऋगतौ इति धातुः, ऋतं नाम गतम् इत्यर्थः। अर्थात् अनन्ते, अनन्तासने ऋतं गतं रूपम् अनन्तम् अनन्तासनम् इति उच्यते। अतः अमृतम् इत्यस्य अनन्तासनम् इत्यर्थः। एवं शब्देनैव तादृश अर्थः उपलभ्यते इति अत्र प्रदर्शितम्। अमनन्तं विदुर्बुधुः बुधाः इत्येकाक्षरमालायाम् उक्तम्। अम् अनन्तं विदुः बुधाः, अम् इत्यस्य अनन्तम् इत्यर्थः इति एकाक्षरमालायामपि अयमर्थः उक्तः। अतः अम् नाम अनन्तं, बुधाः विदुः। अतः अमृतम् इत्यस्य अम् ऋतम् इति पदच्छेदः। अम् अनन्तं, ऋतं गतं रूपम्। अतः अमृतम् इत्यस्य अनन्तासनगतं रूपम् इत्यर्थः। अनन्तरं द्वितीयः अर्थः कः? इदानीम् अमृतम् अभूत्, क्षेमम् अभयम् इति वर्तते। विकुण्ठनाम्नः विकुण्ठनाम्नः विकुण्ठायाः अपत्यं पुमान् वैकुण्ठः, अयं भगवतः नामधेयं, भागवते एव उच्यते। विकुण्ठा इति स्त्रियः नामधेयं, तस्याम् अयं भगवान् समुत्पन्नः, अतः वैकुण्ठः इति भगवतः एव नामधेयं भवति, वैकुण्ठः इति। विकुण्ठनाम्नः अपमृत्युलक्षणं इदानीं पुनः उच्यते इग, तद्भवति इग वैकुण्ठाख्यं, क्षेमं नाम वैकुण्ठाख्यम् इति अत्र लिखितं। तत्र विकुण्ठनाम्नः अपमृत्युलक्षणं विकुण्ठ इति उच्यते। एवञ्च विकुण्ठनाम्नः अपमृत्युलक्षणं क्लेशं क्षितिनोति इति क्षेमम्, क्षिणोति इति क्षेमम्। अतः क्षेमम् इति तस्य नामधेयं, वैकुण्ठाख्यम् इत्यर्थः। अनन्तरम् अतः क्षेमशब्दात् वैकुण्ठलोकः कथम् उत्पद्यते, सः अर्थः कथं गच्छति, कथम् आगच्छति इति अस्मिन् विषये एतदुक्तम् अस्माभिः। विकुण्ठनाम्नः अपमृत्युलक्षणं क्लेशं क्षितिनोति इति क्षेमं वैकुण्ठाख्यं भगवतः रूपम्। अनन्तरं पुनः अभयम् इति वर्तते। अभयं नाम तस्य अर्थः कः अस्माभिरुक्तम् इति चेत् नारायणाख्यं रूपं भवति। अभयम् इत्यस्य पदच्छेदः एवं, बादीप्तौ इति धातुः,
एवञ्च बादीप्तो इति धातोः दीप्तिः नाम प्रकाशः। दीप्तिविरोधित्वात् अभानि अभानि कानि जलानि इत्यर्थः। प्रकाशविरोधित्वं प्रकाशः न भवति कुत्र जले, अतः अभानि इत्यस्य अर्थः कः जलानि इत्यर्थः। अभानि याति आप्नोति आश्रयत्वेन स्वीकरोति, अर्थात् जलानि आश्रयत्वेन स्वीकरोति, अतः अभयम् इत्यस्य नारायणः इत्यर्थः। नारायण शब्दस्य अर्थः कः आपो नारा इति प्रोक्ताः आपो वै नरसूनवः अयनं तस्यतः पूर्वं तेन नारायण स्मृतः इति वर्तते। अतः नारायण शब्दस्य अर्थः कः जले जलाश्रयत्वं क्षीरसमुद्रे नारायणः तिष्ठति, अतः जलाश्रयत्वम् इत्यर्थः नारायण शब्दस्य। एकः सोऽपि अर्थः भवति। अतः अभयम् इत्यस्य स एव अर्थः। भादीप्तिः भादीप्तो इति धातुः भा इत्यस्य दीप्तिः इत्यर्थः। दीप्तिविरोधित्वात् अभानि जलानि जलानि। दीप्तिविरोधित्वं कथम् इति चेत् दीप्तिः नाम वह्निः। यदा जलस्य संयोगः वह्नेः भवति तदानीं वह्निः नश्यति। एवञ्च दीप्तिविरोधित्वं वह्निविरोधित्वं जलस्य वर्तते। अतः अभानि अभयम् इत्यत्र अभानि अभानि याति आप्नोति आश्रयत्वेन स्वीकरोति, अतः अभयम् इत्यस्य अर्थः कः नारायणाख्यं रूपम् इत्यर्थः। एवञ्च रूपत्रयम् अत्र उक्तम् अनन्तासनं वैकुण्ठाख्यं रूपम् अपि च नारायणाख्यं रूपम् इति रूपत्रयं येषु त्रिषु मूर्धसु अर्थसु मूर्धसु इत्यस्य उत्तमेषु बहुलक्षोचितेषु पुरेषु अधायि निहितम्। तस्मात् अनन्तासन वैकुण्ठ नारायणाः एते स्वरूपांशाः इत्युच्यन्ते। भिन्नांशाः जीवाः स्वरूपांशाः एते अनन्तासन वैकुण्ठ नारायणाः स्वरूपांशाः येषु लोकेषु सन्तीति तदुक्तं स्वरूपांशो विभिन्नांश इति द्वेधांश इष्यते इति लिखितं। त्रिमूर्धासन् हरिर्दत्ते द्युत्रये मूर्धमिस्त्रिभिः इत्यादिना ब्रह्म विष्णु महेश्वरात्मना त्रयः मूर्धानः यस्य सः त्रिमूर्धा इत्यपि वक्तुं शक्यते। त्रिमूर्धासन् हरिर्दत्ते इति वर्तते। तस्य मूर्धसु सत्यलोकः वैकुण्ठलोकः कैलासलोकः इत्याख्यस्थानेषु तेषामेव नामान्तरविशिष्टम् अमृतम् इत्यादि रूपत्रयम् अधायि इति अपव्याख्यानम् अपहस्तितम्। तथा अपव्याख्यानं यत् कृतं तदपहस्तितम्। तत् न तादृशव्याख्यानं न करणीयं, किन्तु एतदुक्तं स्वरूपांशाः अनन्तासन वैकुण्ठ नारायणाः स्वरूपांशाः येषु लोकेषु सन्ति इत्यर्थः अस्य। अतः तदेव अत्र उक्तम् अमृतं क्षेममभयं त्रिमूर्धो अधायि मूर्धसु इति अयमेव अर्थः श्रेयान् इत्युच्यते। हरे नमः। हरे नमः।
धन्यवादः।